शीघ्राय च नमः शीघ्रियाय च तप्याय च नमो वाक्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च धूमे वधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय नमः शिवाय च शिवतराय च नमस्तेत्याय च पूर्याय च नमः भाग्याय च भाग्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च